ऋणमोचक मंगल स्तोत्रम् श्री गणेशाय नमः। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः दरात्मजः पूज्यो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं स्तोत्रमंगारकस्यै तत्पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापी भवति क्वचित् अंगारक महाभाग भगवन भगवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिभक्रदुराराग्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरंची सक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रुणां च भयात् ततः एभिर्द्वादशविश्लोकैर्यः स्तुति च धरासुतं महंतिं श्रियमाप्नोति यपरो धनदो युवां श्रीस्कंदपुराणे भार्गव प्रोक्तं ऋणमोचकमंगलस्तोत्रं संपूर्णम्।